हरिः ओम ओम विष्णु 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 हरि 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 ओम नमः परमात्मने श्री पुराण पुरुषोत्तमस्य विष्णुराज्ञा परोत्तमानस्य अद्य श्री ब्रह्मणो द्वितीय प्रार्धे श्री श्वेतवाराह कल्पे देवश्रुतमनन्तरे अष्टाविंशत्तमे कलियुगे कलिवरसंचरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे श्रीकेशक्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे श्रावणमासे शुक्लपक्षे अष्टम्यां तिथौ सोमवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक राशि स्थिते चंद्र भौम बुध गुरु शुक्र शनिषु एवं ग्रह विशेषण विशिष्टायां सुपुण्यतिथौ मम यजमानः स्वस्थ श्रीमान श्री भारद्वाज गोत्रोत्पन्नः श्री तारकेश्वर दुबे कोलकाता निवासिनः आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं विशेषतः स्वास्थ्यलाभहेतवे तथा च सर्वकार्यसिद्धिहेतवे आदौ गुरुपूजनं तदनन्तर भगवान् आनन्देश्वर शिवलिंगोपरि श्रावण सोमवार पूजा रुद्राभिषेकं संकल्पं च अहं करिष्ये। ओम जजाग्रतो दूरमुदेति देवं तत्सुतश्च तथैवेति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ओम पयो पृथिव्यां पयो खदीप पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिसः सन्तु मह्यं मा। ओम भूर्भुवः श्री भगवते सामसदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। भगवान् शां सदाशिवाय नमो नमः। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानम्। ओम दधिग्रावणोऽकारिकं विष्णोरसशवाजिनः सुरविनोमुखाकृतप्रणायुगुङ्खितारिकता। ओम नमः सम्भवाय च मयो भवाय च नमः। शङ्कराय च महेश्वराय च शिवाय च शिवतराय च। दधिस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। भगवान् शां सदाशिवाय नमो नमः। तदनन्तरं घृतस्नानम्। ओम घृतं मिमिखे घृतमस्य योनि घृते सुतो घृतमस्य अनुपदमावह मातृ स्वाहा घृतं वृक्षभ्यं मा। ओम भूर्भुवः श्री भगवते साम सदाशिवाय नमः। घृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे शरणे सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधं कुरु। तदनन्तरं मधुस्नानम्। ओम मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वेन्नः सन्तो खदेः मधुनक्तमुतो ससो मधुमतपार्थिवं रजं मधुध्योरस्तु नः पिता। मधुस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे शरणे सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृहीतां श्री भगवते साम सदाशिवाय नमः। तदनन्तरं शर्कराय स्नानम्। ॐ हरिः ओम। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मृवारुकमयबन्धनां मृत्योर्मुक्षीयमामृतासु। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमयबन्धनां मृत्योर्मुक्षीयमामृतासु। भूर्भुवः श्री भगवते साम सदाशिवाय नमः। शर्कराय स्नानं समर्पयामि। शर्कराय स्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसा सरस्वती तु पञ्चधा सोदेशे भवत्सलिता। ॐ भूर्भुवः श्री भगवते साम सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। ॐ नमः सम्भवाय च मयो भवाय च नमः। शङ्कराय च महेश्वराय च शिवाय च शिवतराय च। ॐ हरिः ओम। गङ्गे शरणे शिवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवः श्री भगवते साम सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। श्री श्याम सदाशिवार्पणमस्तु। ॐ विष्णवे नमः विष्णवे नमः विष्णवे नमः।